ஸ்ரீ குருபியோ நமக. சர்வரோக நிவாரணியும் சகல காரிய சித்தி தர வல்லதுமான ஸ்ரீமன் நாராயணியம் தியான ஸ்லோகம். சுக்லாம் பரதரம் விஷ்ணும் சசிவர்ணம் சதுர்புஜம் பிரசன்னவதனம் தியாயேத் சர்வ விக்னோபசாந்தயே. குருர் பிரம்மா குருர் விஷ்ணு குருர் தேவோ மகேஸ்வரக குரு சாக்ஷாத் பரபிரம்மா தஸ்மை ஸ்ரீ குரவே நமக. சரஸ்வதி நமஸ்துப்யம் வரதே காமரூபிணி வித்யாரம்பம் கரிஷ்யாமி சித்திர் பவத்து மே சதா. சர்வமங்கள மாங்கல்யே சிவே சர்வார்த்த சாதிகே शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते. शिवं शिवकरं शान्तं शिवात्मानं शिवोत्तमं शिवमार्गप्रणेतारं प्रणतोऽस्मि सदाशिवं. कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः. नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्ग्रये. पीताम्बरं करविराजितशङ्खचक्रं कौमोदके सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि. नारायण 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 नारायण. श्रीहरये नमः. கோபிகா ஜீவனஸ்மரணம் கோவிந்த கோவிந்தா. दशकम् 61 विप्रपत्नि अनुग्रहः. ततश्च बृन्दावनतोऽति दूरतो वनं गतस्त्वं खलु गोपगोकुलैः हृदन्तरे भक्ततरद्विजागणा कदम्बकानुग्रहणाग्रहं वहन् ततो निरीक्ष्य शरणे वनान्तरे किशोरलोकं क्षुदितं तृषाकुलम् अदूरतो यज्ञपरान् द्विजान् प्रतिव्यसर्जयोदि दिव्याचनायतान् गतेष्वतो तेष्वभिधाय ते भिदां कुमारकेष्व बोधनयाचिषु प्रभो श्रुतिस्थिरा अप्यभिनिन्युरश्रुतिं न किञ्चिदूचुश्च महीसुरोत्तमाः अनादरात् किन्नदियो हि बालकाः समाययुर्युक्तमिदं हि यज्वसु चिरादभक्ताः खलु ते महीसुराः कथं हि भक्तं त्वयि तैः समर्प्यते निवेदयध्वं गृहिणीजनाय मां दिशेयुरन्नं करुणाकुलायिमाः इति स्मितार्द्रं भवतेरिता गतास्ते दारकादारजनं ययाचिरे गृहीतनाम्नि त्वयि सम्भ्रमाकुलाश्चतुर्विधं भोज्यरसं प्रगृह्यताः चिरं धृतत्वत्प्रविलोकनाग्रहाः स्वकैर्निरुद्धा अपि तूर्णमाययुः विलोलपिञ्चं चिकुरे कपोलयोः समुल्लसत्कुण्डलमार्द्रमीक्षिते निधाय बाहुं सुहृदं ससीमणि स्थितं भवन्तं समलोकयन्तताः तदा च काचित् त्वदुपागमोद्यता गृहीतहस्तादयितेन यज्वना तदैव सञ्चिन्त्य भवन्तमञ्जसा विवेश कैवल्यमहो कृतिन्यसौ आदाय भोज्याननुगृह्यता पुनस्त्वदङ्गसङ्गस्पृहयो जतीर्गृहं विलोक्य यज्ञाय विसर्जयन्निमाश्चकर्तभर्तॄनपि ता स्वगर्हणान् निरूप्य दोषं निजमङ्गनाजने विलोक्य भक्तिं च पुनर्विचारिभिः प्रबुद्धतत्त्वैः स्वमभिष्टुतो द्विजैर्मरुत्पुराधीश निरुन्धि मे गदान्. श्रीहरये नमः. गोपिका जीवनस्मरणं गोविन्द गोविन्दा. दशकम् 62 गोवर्धन बलिः गोवर्धनमலை वழிपाடு. कदाचित् गोपालान् विहितमक सम्भार विभवान् निरीक्ष्य त्वं शौरे मघवमदमुद्वंसितुमनाः विजानन्नप्येतान् विनय मृदुनन्दादि पशुपान् अपृच्छः को वायं जनक भवतामुद्यम इति बभाषे नन्दस्त्वां सुतननु विधेयो मघवतः मको वर्षे वर्षे सुखयति स वर्षेण पृथिवीं नृणां वर्षायत्तं निखिलमुपजीव्यं महितले विशेषादस्माकं तृणसलिलजीव्या हि पशवः इति श्रुत्वा वाचं पितुरयि भवानाह सरसं दिगे तन्नो सत्यं मघवजनिता वृष्टिरिति यत् अदृष्टं जीवानां सृजति खलु वृष्टि दृष्टिं समुचितां महारण्ये वृक्षाः किमिव बलिमिन्द्राय ददते। इदं तावत् सत्यं यदिह पशवो नः कुलधनं तदा जीव्यायासौ बलिरचलभर्त्रे समुचितः। सुरेभ्योऽप्युत्कृष्टा ननु धरणि देवाक्षितितले ततस्तेऽप्याराध्या इति जगति तत्त्वं निजजनान्। भवद्वाचं श्रुत्वा बहुमतियुतास्तेऽपि पशुपाः द्विजेन्द्राणर्चन्तो बलिमददुरुच्चैक्षितिभृते व्यदुः प्रादक्षिण्यं सुभृशमणमन्नादरयुताः। त्वमादशैलात्मा बलिमखिलमाबीरपुरतः। अवोचश्चैवं तान् किमिह विततं मे निगदितं गिरीन्द्रो नन्वेष स्वबलिमुपभुङ्क्ते स्ववपुषा। अयं गोत्रो गोत्रद्विषि च कुपिते रक्षितुमलं समस्तानित्युक्ता जहृषुरखिला गोकुलजुषः। परिप्रीता याताः खलु भवदुपेता व्रजजुषो व्रजं यावत्तावन्निजमकविभङ्गं निशमयन्। भवन्तं जानन्नप्यधिकरजसाक्रान्तहृदयः न सेहे देवेन्द्रस्त्वदुपरचितात्मोन्नतिरपि। मनुष्यत्वं यातो मधुविदपि देवेष्वविनयं विदत्ते चेन्नष्टस्त्रिदश सदसां कोऽपि महिमा। ततश्च ध्वंसिष्ये पशुपहतकस्य श्रियमिति प्रवृत्तस्त्वां जेतुं सकिलमघवा दुर्मदनिधिः। त्वदावासं हन्तुं प्रलयजलदानम्बरभुवि प्रहिन्वन् बिभ्राणः कुलिशमयमभ्रे भगमनः। प्रतस्तेऽन्यैरन्तर्दहनमरुदाद्यैर्विहसितो भवन्माया नैव त्रिभुवनपति मोहयति कम्। सुरेन्द्र क्रुद्धश्चेद्विजकरुणया शैलकृपयापि अनातङ्कोऽस्माकं नियत इति विश्वास्य पशुपान्। अहो किन्नायातो गिरिभिदिति सञ्चिन्त्य निवसन् मरुद्गेहादेश प्रणुदमुरवैरिन् मम गदान्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। दशकम् 63 गोवर्धन उद्धारणम्। ददृशिरे किल तत्क्षणमक्षतस्तनित जृम्भित कम्पित दिक्तटाः सुषमया भवदङ्गतुलां गता व्रजपदोपरि वारिधरास्त्वया विपुलकरकमिश्रैस्तो यदाराणिपातैः दिशि दिशि पशुपाणां मण्डले दण्ड्यमाने कुपितहरिकृतान्नः पाहि पाहीति तेषां वचनमजित शृण्वन् मा बिभीतेत्यबाणीः। कुलैक खलु गोत्रो दैवतं गोत्रशत्रोर्विहतिमिह सरुन्द्यात् को नु वः संशयोऽस्मिन् इति सहसितवादी देव गोवर्धनाद्रिं त्वरितमुदमुमूलो मूलतो बालदोर्भ्याम्। तदनु गिरिवरस्य प्रोद्धृतस्यास्य तावत् सिकतिलमृदुदेशे दूरतो वारितापे परिकर परिमिश्रान् धेनुगोपानदस्तात् उपनिदददत्ता हस्तपद्मेन शैलम्। भवति विधृतशैले बालिकाभिर्वयस्यैरपि विहितविलासं केलिलापादिलोले सविधमिलितधेनोरेकहस्तेन कण्डो यति सति पशुपालास्तोषमैषन्त सर्वे। अतिमहान् गिरिरेष तु वामके करसरोरुहितं धरते चिरं किमिदमद्भुतमद्रिबलन्विते त्वदवलोकिभिराकति गोपकैः। अहकदाश्यममुष्य वटोर्गिरिं व्यतितबाहुरसाववरोपयेत् इति हरिस्त्वयि बद्धविगर्हणो दिवससप्तकमुग्रमवर्षयत्। अचलति त्वयि देव पदात्पदं गलित सर्वजले च गणोत्करे अपकृते मरुतां पते त्वदभिशङ्कितदिः समुपाद्रवत्। शममुपेयुषि वर्षभरे तदा पशुपदेनुकुले च विनिर्गते भुवि विभो समुपाहित भूधरः प्रमुदितैः पशुपैः परिरेभिषे। धरणिमेव पुरा धृतवानसि क्षितिधरो धरणे तव कश्रमक इति नुतस्त्रिदशैः कमलापते गुरुपुरालय पालय मां गदात्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। दशकम् 64 गोविन्द अभिषेकः गोविन्द पट्टाभिषेकम्। आलोक्य शैलोद्धरणादिरूपं प्रभावमुच्चैस्तव गोपलोकाः विश्वेश्वरं त्वामभिमत्य विश्वे नन्दं भवज्जातकमन्वपृच्छन् गर्गोदितो निर्गदितो निजाय वर्गाय तातेन तव तव प्रभावः पूर्वाधिकस्त्वय्यनुराग येषाम् ऐदिष्ट तावद्बहुमानभारः ततोऽवमानोदित तत्त्वबोधः सुराधिराजः सह दिव्यगव्या उपेत्य तुष्टावसनष्टगर्वः स्पृष्ट्वा पदाब्जं मणिमौलिना ते स्नेहस्नुतैस्त्वां सुरभिः पयोभिर्गोविन्द नामाङ्कितमभ्यषिञ्चत् ऐरावतोपाहृत दिव्यगङ्गा पातोभिरिन्द्रोऽपि च जातहर्षक जगत्त्रयेशे त्वयि गोकुलेशे तथाभिषिक्ते सति गोपवाटक नाकेऽपि वैकुण्ठपदेऽप्यलभ्यां श्रियं प्रपेदे भवतः प्रभावात् कदाचिदन्तर्यमुनं प्रभाते स्नायन् पिता वारुणपूरुषेण नीतस्तमानेतुमगः पुरीं त्वं तां वारुणीं कारणमत्यरूपः ससम्भ्रमं तेन जलाधिपेन प्रपूजितस्त्वं प्रतिगृह्य तातम् उपागतस्तत्क्षणमात्मगेहं पिता वदत्तच्चरितं निजेभ्यः हरिं विनिश्चित्य भवन्तमेतान् भवत्पदालोकन बद्धतृष्णान् निरीक्ष्य विष्णो परमं पदं तद्दुरापमन्यै स्वमदीदृशस्तान् पुरत्परानन्दरसप्रवाह प्रपूर्ण कैवल्यमहापयोदौ चिरं निमग्नाः खलु गोपसङ्गास्त्वयैव भूमन् पुनरुद्धृतास्ते करबदरवदेवं देव कुत्रावतारे निजपदमणवाप्यं दर्शितं भक्तिभाजां तदिह पशुपरूपी त्वं हि साक्षात् परात्मा पवनपुरनिवासिन् पाहि मामामयेभ्यः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द கோவிந்தா. தசகம் 65 கோபீனாம் பகவத் சமீப கமனம். கோபியர்கள் பகவானின் அருகில் செல்லுதல். ராசக்கிரீடை 1. கோபீஜனாய கதிதம் நியமாவசானே மாரோத்சவம் வமத சாதயிதும் பிரவருத்தக சாந்திரேண சாந்திரமகசா சிசிரீகிருதாஷே பிராபூரயோ முரளிகாம் யமுனாவனாந்தே सम्मूर्छनाभिरुदितस्वरमण्डलाभिः सम्मूर्छयन्तमखिलं भुवनान्तरालं त्वद्वेणुनादमुपकर्ण्य विभो तरुण्यस्तत्तादृशं कमपि चित्तविमोहमापुः तागेककृत्य निरतास्तनयप्रसक्ताः कान्तोपसेवनपराश्च सरोरुकाक्ष्यः सर्वं विसृज्य मुरलीरवमोहितास्ते कान्तारदेशमयि कान्ततनो समेताः काशिन्निजाङ्गपरिभूषणमाद दानाः वेणुप्रणादमुपकर्ण्य कृतार्द्रभूषाः त्वामागताननु तथैव विभूषिताभ्यः ता एव संरुरुचिरे तव लोचनाय हारं नितम्बभुवि काचन धारयन्ति काचीं च कण्ठभुवि देव समागता त्वां हारित्वमात्मजगणस्य मुकुन्द तुभ्यं व्यक्तं बभाष इव मुग्धमुखी विशेषात् काचित् कुचे पुनरसज्जित कञ्चुलीका व्यामोहतः परवधूभिरलक्ष्यमाणा त्वामाययौ निरुपम प्रणयातिभार राज्याभिषेक विदये कलशीधरेव काश्चिद् गृहात् किल निरेतुमपारयन्त्यस्त्वामेव देव हृदये सुदृढं विभाव्य देहं विधूय परचित् सुखरूपमेकं त्वामाविशन् परमिमाननुधन्यधन्याः जारात्मना न परमात्मतया स्मरन्त्यो नार्यो गताः परमहंस गतिं क्षणेन तं त्वां प्रकाश परमात्मतनुं कथञ्चित् चित्ते वहन्नमृतमश्रममश्नुवीय अभ्यागताभिरभितो व्रजसुन्दरीभिर्मुग्धस्मितार्द्रवदनः करुणावलोकी निस्सीमकान्तिजलधिस्त्वमवेक्ष्यमाणो विश्वैकहृद्य हर मे पवनेश रोगान्। श्रीहरये नमः। गोपिका ஜீவனஸ்மரணம் கோவிந்த கோவிந்தா. தசகம் 66 கோபீஜன ஆஹ்லாதனம். கோபியர்களை மகிழ்வித்தல். ராசக்கிரீடை 2. உபயாதானாம் சுதிருஷாம் குசுமாயுதபானபாத விவசானாம் அபிவாஞ்சிதம் விதாத்தும் கிருதமதிரபிதா ஜகாத வாமமிவ ககனகதம் முனிநிவகம் ஸ்ராவயிதும் ஜகித குலவதூ தர்மம் தர்மியம் கலு தே வச்சனம் கர்ம து நோ நிர்மலஸ்ய விஸ்வாஸ்யம் ஆகர்ண்யதே பிரதீபாம் வாணி மேனி திருஷ பரந்தீனாகா மாமா கருணா சிந்தோ பரித்யஜேத்யதி சிரம் விலேபுஸ்தாஹ தாசாம் ருதிதைலபிதைः கருணாகுலமானசோ முராரி த்வம் தாபிः समं प्रवृत्तो यमुना पुलिनेषु काममभिरन्तुं चन्द्रकरस्यन्दलसत्सुन्दर यमुना तटान्तवीतीषु गोपीजनोत्तरीयैरापादित संस्तरोऽन्यशीदस्त्वं सुमधुरनर्मालपनैः करसङ्ग्रहणैश्च चुम्बनोल्लासैः गाढालिङ्गनसङ्गैः त्वमङ्गनालोकमाकुली चकृषे। वासोहरणदिने यद्वासोहरणं प्रतिश्रुतं तासां तदपि विभोरसविवश स्वान्तानां कान्तसुब्रुवामददाह। कन्दलितघर्मलेशं कुन्दमृदुस्मेरवक्त्रपातोजं नन्दसुतत्वां त्रिजगत्सुन्दरमुपगूह्य नन्दिता बालाः। विरहेष्वङ्गारमयः शृङ्गारमयश्च सङ्गमे हि त्वं नितरामङ्गारमयस्तत्र पुनः सङ्गमेऽपि चित्रमिदम्। राधा तुङ्गपयोदर साधु परिरम्बलोलुपात्मानम् आराधये भवन्तं पवनपुराधीश शमय सकलगदान्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। தசகம் 67 பகவதः திரோதானம் புனః பிராதுர்பாவக ச. பகவானின் மறைவும் மறு தோற்றமும். ராசக்கிரீடை 3. स्फुरत्परानन्दरसात्मकेन त्वया समासादितभोगलीलाः असीममानन्दभरं प्रपन्ना महान्तमापुर्मदमम्बुजाक्ष्यः निलीयते सौमयि मय्यमायं रमापतिर्विश्वमनोभिरामः इति स्म सर्वाः कलिताभिमानाः निरीक्ष्य गोविन्दतिरोहितो भूः। राधाभिधां तावदजातगर्वामतिप्रियां गोपवधूं मुरारे भवानुपादाय गतो विदूरं तया सह स्वैरविकारकारी तिरोहिते तत्त्वयि जाततापाः समं समेताः कमलायताक्ष्यः वने वने त्वां परिमार्गयन्त्यः विषादमापुर्भगवन्नपारं। हा चूत हा चम्पककर्णिकार हा मल्लिके मालति बालवल्यः किं दीक्षितो नो हृदयैकचोरः इत्यादिता स्वत्प्रवणा विलेपुः निरीक्षितोऽयं सखि पङ्कजाक्षः पुरो ममेत्याकुलमालपन्ती त्वां भावना चक्षुषि वीक्ष्य काचिर्तापं सखीनां द्विगुणी चकार। त्वदात्मिकास्ता यमुना तटान्ते तवाणुचक्रुः किल चेष्टितानि विचित्य भूयोऽपि तथैव मानात् त्वया विमुक्तां ददृशुश्च राधां ततः समं ता विपिने समन्ता तमोऽवतारावधि मार्गयन्त्यः पुनर्विमिश्र यमुना तटान्ते वृषं विलेपुश्च जगुर्गुणांस्ते तथा व्यथा सङ्कुलमानसानां व्रजाङ्गनानां करुणैकसिन्धो जगत्त्रयी मोहनमोहनात्मा त्वं प्रादुरासीरयि मन्दहासी सन्दिग्ध सन्दर्शनमात्मकान्तं त्वां वीक्ष्य तन्व्यः सहसा तदानीं किं किं न चक्रुः प्रमदाति भारात् सत्वं ददात् पालय मारुतेश। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। தசகம் 68 கோபிகானாம் பரம ஆஹ்லாதக கோபியர்களின் பெரும் மகிழ்ச்சி. ராசக்கிரீடை 4. தவ விலோகனா கிருஷ்ணா கோபிகா ஜனாக பிரமத சங்குலா கிருஷ்ணா பங்கஜேக்ஷணாக அமிர்ததாரயா கிருஷ்ணா சம்ப்ளுதா இவ ஸ்திமிததாம் தது கிருஷ்ணா த்வத்புரோகதாக ததனு காச்சன கிருஷ்ணா த்வத்கராம்புஜம் சபதி गृह्णति कृष्णा निर्विशङ्कितं गणपयोदरे कृष्ण सन्निधाय सा पुलकसंवृता कृष्ण तस्तुषीचिरम् तव विभो परा कृष्ण कोमलम्बुजं निजगलातरे कृष्ण पर्यवेष्टयत् गलसमुद्गतं कृष्ण प्राणमारुतं प्रतिनिरुन्दति कृष्ण वाति हर्षुला अपगतत्रपा कृष्ण कापि कामिनी तव मुकाम्बुजात् कृष्ण पूगचर्वितम् प्रतिगृह्य तत् कृष्ण वक्त्रपङ्कजे निदधति गता कृष्ण पूर्णकामताम् विकरुणो वने कृष्ण संविहाय माम् अपगतोऽसि का कृष्ण त्वामिह स्पृशेत् इति सरोषया कृष्ण तावदेकया सजललोचनं कृष्ण वीक्षितो भवान् इति मुदा कुलै कृष्ण वल्लवी जनैः सममुपागतो कृष्ण यामुने तटे मृदुकुचाम्बरै कृष्ण कल्पितासने गुसृणबासुरे कृष्ण पर्यशोभताः कतिविधा कृपा कृष्ण केऽपि सर्वतो धृतदयोदया कृष्ण केचिदाश्रिते कतिचिदीदृशा कृष्ण मादृशेष्वपि। इति अभिहितो भवान् कृष्ण वल्लवी जनैः। अयि कुमारिका राधेनैव शङ्क्यताम् कठिनता मयि राधे प्रेम कातरे। मयि तु चेतसो राधे ऊणुवृत्तये कृतमिदं मये राधेत्यूचिवान् भवान्। अयि निशम्यतां राधे जीववल्लभाः प्रियतमो जनो राधे नेदृशो मम। तदिह रम्यतां राधे रम्ययामिनीषु अनुपरोधमेत् राधे आलपो विभो। इति गिरादिकं कृष्णमोदमेधुरैः व्रजवधूजनैः कृष्ण साकमारमन्। कलितकौतुको कृष्णरासकेलने गुरुपुरीपते कृष्ण पाहि मां गदात्। गुरुपुरीपते कृष्ण पाहि मां गदात्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। தசகம் 69 ராசக்ரீடா ராசக்ரீடை 5. केशपाशधृतपिञ्चिका वितति सञ्चलन् मकरकुण्डलम् हारजालवनमालिका ललितमङ्गरागगणसौरभम् पीतचेलधृतकाञ्चि काञ्चितमुदञ्जदंशुमणिनूपुरम् रासकेलि परिभूषितं तव हि रूपमीश कलयामहे। तावदेव कृतमण्डने कलितकञ्चुलीककुचमण्डले गण्डलोलमणिकुण्डले युवतिमण्डले तपरिमण्डले अन्तरा सकलसुन्दरी युगलमिन्दिरा रमण सञ्चरन् मञ्जुलां तदनुरासकेलिमयि कञ्जनाभ समुपाददाः। वासुदेव तव भासमानमिह रासकेलिरससौरभम् दूरतोऽपि खलु नारदागदितमाकलय्य कुतुकाकुला। वेषभूषणविलासपेशलविलासिनी शतसमावृता नाकतो युगपदागता वियति वेगतोत सुरमण्डली। वेणुनादकृततानदानकलगानरागगतियोजना लोभनीय मृदुपादपातकृततालमेलनमनोहरम् पाणिसङ्क्वणितकङ्कणं च मुकुरं सलम्बितकराम्बुजम् श्रोणिबिम्बचलदम्बरं भजत रासकेलिरसडम्बरम् श्रद्धया विरचितानुगानकृततारतारमधुरस्वरे नर्तनेत ललिताङ्गहारलुलिताङ्गहारमणिभूषणे सम्मदेन कृतपुष्पवर्षमलमुन्मिषद्दिविशदां कुलम् चिन्मये त्वयि निलीयमानमिव सम्मुमोह सवधूकुलम् स्विन्न सन्न तनुवल्लरी तदनु कापि नाम पशुपाङ्गना कान्तमं समवलम्बते स्म तव तान्तिभारमुकुलेक्षणा। काचिदाचलितकुन्तला नवपटीरसारगणसौरभम् वञ्चनेन तव सञ्चुचुम्ब भुजमञ्चितोरुपुलकाङ्कुरा। कापि गण्डभुवि सन्निधाय निजगण्डमाकुलितकुण्डलम् पुण्यपूरनिधिरन्ववाप तव पूगचर्वितरसामृतम् इन्दिरा विकृतिमन्दिरं भुवनसुन्दरं हि नटनान्तरे त्वामवाप्य ददुरङ्गणा किमु न सम्मदोन्मददशान्तरम् गानमीश विरतं क्रमेण किल वाद्यमेलनमुपारतम् ब्रह्म सम्मदरसाकुला सदसि केवलं न ऋतुरङ्गणाः नाविदन्नपि च नीविकां किमपि कुन्तलीमपि च कञ्चुलीं ज्योतिषामपि कदम्बकं दिवि विलम्बितं किमपरं ब्रुवे। मोदसीं निभुवनं विलाप्य विहृतिं समाप्य च ततो विभो केलि संहृदित निर्मलाङ्गनवघर्मलेश सुभगात्मनां मन्मता सहन चेतसां पशुपयोषितां सुकृतचोदित। तावदा कलितमूर्तिराददितमारवीर परमोत्सवान् केलिभेदपरिलोलिताभिरतिलालिताभिरवलालिभिः स्वैरमीशननुसूरजापयसि चारुनाम विहृतिं यदा काननेऽपि च विसारि शीतलकिशोरमारुतमनोहरे सूनसौरभमये विलेसितविलासिनी शतविमोहनम्। कामिनीरिति हि यामिनीषु खलु कामनीयकणिदे भवान्। पूर्णसम्मदरसार्णवं कमपि योगि गम्यमनुभावयन् ब्रह्मशङ्करमुखानपीह पशुपाङ्गनासु बहुमानयन्। भक्तलोकगमनीयरूपकमनीय कृष्ण परिपाहि माम्। श्रीहरये नमः. கோபிகா ஜீவனஸ்மரணம் கோவிந்த கோவிந்தா. தசகம் 70 சுதர்சன சாப மோக்ஷக சங்கச்சூட வதக அரிஷ்ட வதக ச. இதி த்வயி ரசாகுலம் ரமிதவல்லபே வல்லவாக கதாபி புரமம்பிகா கமிதுரம்பிகா கானனே சமேத்ய பவதா சமம் நிஷி நிஷேவ்ய திவ்யோத்சவம் சுகம் சுஷுபுரக்ரசீத் व्रजपमुग्रनागस्तदा समुन्मुखमतोन्मुखैः अभिहतेऽपि तस्मिन् बलात् अमुञ्चति भवत्पदे न्यपति पाहि पाहीति तैः तदा खलु पदा भवान् समुपगम्य पस्पर्शतम् बभौ स च निजां तनुं समुपसाद्य वैद्याधरीम्। सुदर्शनधर प्रभो ननु सुदर्शनाख्योऽस्म्यहं मुनीन् क्वचिदपाहसं तैह मां व्यदुर्वाहसं भवत्पदसमर्पणात् अमलतां गतोऽस्मीत्यसौ स्तुवन् निजपदं ययौ व्रजपदं च गोपामुदा। कदापि खलु सीरिणा विहरति त्वयि स्त्रीजनैः जहारधनदानुग सखिल शङ्खचूडो बलाः अतिद्रुतमनुद्रुत स्वमतमुक्तनारीजनं रुरोजित शिरोमणिं हलभृते च तस्य ददाह दिनेषु च सुहृज्जनैः सखवणेषु लीलापरं मनोभव मनोहरं रसितवेणुनादामृतं भवन्तममरीदृशाम् अमृतपारणादायिनं विचिन्त्य किमुना लपन् विरहतापिता गोपिकाः। भोजराजभृतकस्त्वत कश्चेत् कष्टदुष्टपथदृष्टिररिष्टक निष्ठुराकृतिरपष्टुनिनादस्तिष्ठते स्म भवते वृषरूपी शाक्वरोत जगति धृतिहारी मूर्तिमेष बृहतीं प्रददानक पङ्क्तिमाशु परिगूर्ण्य पशूनां छन्दसां निधिमवाप भवन्तम् तुङ्गशृङ्गमुखमाश्वभियन्तं सङ्गृह्य रभसादभियन्तं भद्ररूपमपि दैत्यमभद्रं मर्दयन्न मदयः सुरलोकं चित्रमद्य भगवन् वृषगाता सुस्थिराजनिवृषस्थितिरुर्व्यां वर्धते च वृषचेतसि भूयान् मोदयित्यभिनुतोऽसि सुरैस्त्वम् औक्षकाणि परिधावत दूरं वीक्ष्यतामयमिहोक्षविभेदी इत्थमातकसितैः सख गोपैः गेहगस्त्वमववात पुरेश. श्रीहरये नमः. கோபிகா ஜீவனஸ்மரணம் கோவிந்த கோவிந்தா. தசகம் 71 கேஷி வதக व्योमासुर வதக ச. யத்னேஷு சர்வேஷ்வபி நாவகேஷி கேஷி சபோஜேஷி துரிஷ்ட பந்துகு த்வம் சிந்துஜாவாப்ய இதீவ மத்வா சம்பிராப்தவான் சிந்துஜவாஜி ரூபக கந்தர்வதாமேஷ கதோபி ரூக்ஷைர்நாதை சமுத்வேஜித சர்வலோகக பவத்விலோகாவதி கோபவாட்டீம் பிரமத்ய பாபः புனராபதத்வாம் ताक्ष्यापिताङ्ग्रेस्तव ताक्ष्य एषः चिक्षेप वक्षो भुवि नाम पादं भृगोः पदाघातकथां निशम्य स्वेनापि शक्यं तदितीव मोहात् प्रवञ्चयन्नस्य कुराञ्चलं द्राक् अमुञ्च चिक्षेपि तदूरदूरं सम्मूर्छितोऽपि ह्यतिमूर्छितेन क्रोधोष्मणा खादितुमादृतस्त्वां त्वं वाहदण्डे कृतदीश्च वाहा दण्डं यदास्तस्य मुखे तदानीं तद्वृद्धिरुद्धश्वसनो गता सप्ति भवन्नप्ययमैक्यमागात् आलम्बमात्रेण पशोऽसुराणां प्रसादके नूत्न इवाश्वमेधे कृते त्वया हर्षवशात् सुरेन्द्रास्त्वां तुष्टुवुः केशव नामधेयं कंसायते शौरिसुतत्वमुक्त्वा तं तद्वदोत्कं प्रतिरुध्य वाचा प्राप्तेन केशिक्षपणावसाने श्रीनारदेन त्वमभिष्टुतो भूः कदापि गोपैः सह काननान्ते निलायन क्रीडनलोलुप रूपं त्वां मयात्मजः प्राप दुरन्तमायो व्योमाभिदो व्योमचरो परोधि स चोरपालायितवल्लवेषु चोरायितो गोपशिशून् पशुंश्च गुहासु कृत्वा पिददेशिलाभे स्त्वया च बुद्ध्वा परिमर्दितो भूत्। एवं विदैशाद्भुतकेलिभेदैरानन्दमूर्छामतुलां व्रजस्य पदे पदे नूतनयन्न सीमां परात्मरूपिन् पवनेश पायाः। श्रीहरये नमः। கோபிகா ஜீவனஸ்மரணம் கோவிந்த கோவிந்தா. தசகம் 72 அக்ரூராகமனம், அக்ரூரரின் வருகை. कंसोत नारदगिरा व्रजवासिनं त्वाम् आकर्ण्य दीनहृदय सखि गान्धिनेयम् आहूय कार्मुकमकच्चलतो भवन्तम् आनेतुमेनमखिनो दहिनातशायिन् अक्रूर एष भवदङ्घ्रिपरश्चिराय त्वद्दर्शनाक्षममनाक्षितिपालभीत्या तस्याज्ञयैव पुनरीक्षितुमुद्यतस्त्वाम् आनन्दभारमतिभूरितरं बभार। सोऽयं रतेन सुकृती भवतो निवासं गच्छन् मनोरथगणां स्वयि धार्यमाणान् आस्वादयन् मुकुरपाय भयेन दैवं सम्प्रार्थयन् पति न किञ्चिदपि व्यजानात्। द्रक्ष्यामि वेदशतगीतगतिं पुमांसं स्प्रक्ष्यामि किं स्विदपि नाम परिष्वजेयं किं वक्ष्यते स खलु मां क्वनु वीक्षितः स्यात्। इत्थं निनाय स भवन्मयमेव मार्गं भूयः क्रमादभिविशन् भवदङ्घ्रिपूतं बृन्दावनं हरविरिञ्च सुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे किं किं दशान्तरमवापन पङ्कजाक्ष पश्यन्न वन्दत भवद्विहृतिस्थलानि पांसुष्ववेष्टत भवच्चरणाङ्कितेषु किं ब्रूमहे बहुजनाहि तदापि जाताः एवं तु भक्तितरला विरलाः परात्मन्। सायं स गोपभवनानि भवच्चरित्र गीतामृत प्रसृत कर्णरसायनानि पश्यन् प्रमोद सरितेव किलोक्यमानो गच्छन् भवद्भवन सन्निधि अन्वयासीत्। तावद्ददर्श पशुदोकविलोकलोलं भक्तोत्तमागतिमिव प्रतिपालयन्तं भूमन् भवन्तमयमग्रजवन्तमन्तर्ब्रह्मानुभूतिरससिन्धुमिवोद्वमन्तं सायन्तनाप्लव विशेष विविक्तगात्रौ द्वौ पीतनीलरुचिराम्बरलोभनीयौ नातिप्रपञ्चधृतभूषणचारुवेषौ मन्दस्मितार्द्रवदनौ स युवां ददर्श। दूराद्रता समवरुह्य नमन्तमेनम् उत्थाप्य भक्तकुलमौलिमतोपगूहन् हर्षान्विताक्षरगिरा कुशलानुयोगी पाणिं प्रगृह्य सबलोत गृहं निनेय। नन्देन साकममितादरमर्चयित्वा तं यादवं तदुदितां निशमय्य वार्तां गोपेषु भूपतिनिदेशकथां निवेद्य नानाकथाभिरिहतेन निशामनैषीः। चन्द्रागृहे किमुत चन्द्रभगागृहेनु राधागृहेनु भवने किमु मैत्रविन्दे दूतो विलम्बत इति प्रमदाभिरुच्चैः आशङ्कितो निशिमरुत्पुरणातपायाः। श्रीहरये नमः. கோபிகா ஜீவனஸ்மரணம் கோவிந்த கோவிந்தா. தசகம் 73 பகவதः மதுராபுர யாத்ரா, கண்ணனின் மதுரா பயணம். நிஷமய்யத வார்த்தயான வார்த்தாம் ரிஷமார்த்தா பசுபால பாலிகாஸ்தாகா கிமிதம் கிமிதம் கதன்விதீமாகா சமவேதா பரிதேவிதான்ய குர்வன் கருணாநிதிரேஷ நந்த சூனுகு கதமஸ்மான் விசృஜேதனன்யநாதாகா வதனः கிமு दैवमेवमासीत् इति तास्वद्गतमानसा विलेपुः चरम प्रखरे प्रतिष्ठमानः सकपित्रा निजमित्रमण्डलैश्च परितापभरं नितम्बिनीनां शमयिष्यन् व्यमुचः सकायमेकम् अचिरादुपयामि सन्निधिं वो भविता साधु मयैव सङ्गमश्रीः अमृताम्बुनिधौ निमज्जयिष्ये धृतमिष्याश्वसितावदूरकार्षीः सविषादभरं सयाञ्चमुच्चैः अतिदूरं वनिताभिरीक्ष्यमाणः मृदु तद्दिशि पातयन्नपाङ्गान् सबलो क्रूररतेन निर्गतो भूः अनसा बकुलेन वल्लभानां मनसा चानुगतोत वल्लभानां वनमार्तमृगं विषण्ण वृक्षं समतीतो यमुना तटीमयासीः नियमाय निमज्य वारिणि त्वामभिवीक्ष्यातरतेऽपि गान्धिनेयः विवशो जनिकिन्विदं विभोस्ते ननु चित्रं त्ववलोकनं समन्तात् पुनरेष निमज्य पुण्यशाली पुरुषं त्वां परमं भुजङ्गभोगे अरिकम्बुगदाम्बुजैः स्फुरन्तं। सुरसिद्धौघपरीतमालुलोके स तदा परमात्मसौख्यसिन्धौ विनिमग्नः प्रणुवन् प्रकारभेदैः अविलोक्य पुनश्च हर्षसिन्धोरनुवृत्य पुलकावृतो ययौ त्वाम्। किमु शीतलिमामकाञ्जलेय पुलकोऽसाविति चोदितेन तेन अतिहर्षनिरुत्तरेण सार्धम् रतवासी पवनेश पाहि मां त्वम्। श्रीहरये नमः। கோபிகா ஜீவனஸ்மரணம் கோவிந்த கோவிந்தா. தசகம் 74 பகவதः மதுராபுரி பிரவேசக. கண்ணன் மதுராபுரிக்குள் பிரவேசித்தல். சம்பிராப்தோ மதுராம் தினாத விகமே தத்ராந்தரஸ்மின் வசன் ஆராமே விகிதாசன சகி ஜனைர்யாத புரீமீக்ஷிதும் பிராபோ ராஜபதம் சிரஸ்ருதி திருதவ்யாலோக கௌதூகல ஸ்ரீ பும்சோத்யதகன்ய புண்ணிய நிகலைராகிருஷ்யமானோனு கிம் त्वत्पादद्युतिवत्सराग सुभगास्त्वन्मूर्तिवद्योषितः सम्प्राप्ता विलसत्पयोदररुचो लोला भवद्दृष्टिवत् हारिण्यस्त्वदुरस्थलीवदयिते मन्दस्मितप्रौढिवत् नैर्मल्योल्लसिताः कचौगरुचिवत् राजत्कलापाश्रिताः तासामाकलयन्नपाङ्गवलनैर्मोदं प्रकर्षाद्भुत व्यालोलेषु जनेषु तत्र रजकं कञ्चित् पटीं प्रार्थयन् कस्ते दास्यति राजकीयवसनं याहीति तेनोदितः सद्यस्तस्य करेण शीशमकृता सोऽप्यापपुण्यां गतिं भूयो वायकमेकमायतमतिं तोषेण वेशोचितं दाश्वां संस्वपदं निनेत सुकृतं को वेद जीवात्मनां मालाभिस्तबकैस्तवैरपि पुनर्मालाकृता मानितो भक्तिं तेन वृतां दिदेशितपरां लक्ष्मी च लक्ष्मीपते। कुब्जामब्जविलोचनापति पुनर्दृष्ट्वाङ्गरागीतया दत्ते साधु किलाङ्गरागमददास्तस्यामकान्तं हृदि चित्तस्तामृजुतामत प्रतयितुं गात्रेऽपि तस्या स्फुटं गृह्णन् मञ्जुकरेण तामुदनयस्तावज्जगत्सुन्दरीं तावन्निश्चितवैभवास्तव विभो नात्यन्तपापा जनाः यत्किञ्चित् ददते स्म शक्त्यनुगुणं ताम्बूलमाल्यादिकं गृह्णानः कुसुमादि किञ्चन तदा मार्गे निबद्धाञ्जलिः नातिष्ठं बतः यतोऽद्य विपुलामार्तिं व्रजामि प्रभो येष्यामीति विमुक्तयापि भगवन्नालीपदात्यातया दूरात् कातरया निरीक्षितगतिस्त्वं प्राविशो गोपुरम् आघोषाणुमितत्वदागममः हर्षोल्लसद्देवकी वक्षोज प्रगलत्पयोरसमिषा त्वत्कीर्तिरन्तर्गता आविष्टो नगरी महोत्सववतीं कोदण्डशालां व्रजन् माधुर्येण नु तेजसानुपुरुषैर्दूरेण दत्तान्तरः स्रग्भिर्भूषितमर्चितं वरदनुर्मामेति वादात् पुरः प्रागृह्णा समरोपयः किल समाक्राङ्क्षीरबाङ्क्षीरपि श्वः कंसक्षपणोत्सवस्य पुरतः प्रारम्भतूर्योपमः चापध्वंसमहाध्वनिस्तव विभो देवानरोमाञ्चयत् कंसस्यापि च वेपतुस्तदुदितः कोदण्डकण्डद्वयी चण्डाभ्याकतरक्षिपूरुषरवैरुत्कूलितो भूत्वया शिष्टैर्दुष्टजनैश्च दृष्टमहिमा प्रीत्या च भीत्या ततः सम्पश्यन् पुरसम्पदं प्रविचरन् सायं गतो वाटिकां श्रीदाम्ना सह राधिका विरहजं खेदं वदन् प्रस्वपन् आनन्दन्नवतार कार्यघटनाद्वातेश संरक्ष माम्। श्रीहरये नमः. கோபிகா ஜீவனஸ்மரணம் கோவிந்த கோவிந்தா. தசகம் 75 கம்சவதக. பிராத்தः சந்திரஸ்த भोजक्षितिपति वचसा प्रस्तुते मल्लतूर्ये सङ्गे राज्ञा च मञ्चाणभिययुषि गते नन्दगोपेऽपि हर्म्यम् कंसे सौदादिरूढे त्वमपि सखबलः सानुगश्चारुवेशो रङ्गद्वारं गतो भूकुपितकुवलया पीड नागावलीडम् पापिष्टापेहि मार्गाद्रुतमिति वचसा निष्ठुरक्रुद्धबुद्धेः अम्बष्टस्य प्रणोतादधिकजवजुषा हस्तेन गृह्यमाणः केलीमुक्तोत गोपीकुचकलशचिरस्पर्धिनं कुम्भमस्य व्याकत्यालीयता स्वं चरणभुवि पुनर्निर्गतो वल्गुहासी हस्तप्राप्योऽप्यगम्यो झटिति मुनिजनस्येव धावन् गजेन्द्रं क्रीडन्नापत्य भूमौ पुनरपि पततस्तस्य दन्तं सजीवम् मूलादुन्मूल्य तन्मूलगमहितमकामौक्तिकान्यात्मभिः। प्रियमित्रे प्रादास्वं हारमेभिर्ललित विरचितं राधिकायै दिशेति गृह्णाणं दन्तमंसे युतमत हलिना रङ्गमङ्गाविशन्तं त्वां मङ्गल्याङ्गभङ्गीरवसकृतमनोलोचना वीक्ष्य लोकाः हंहो धन्योऽनुनन्दो न हि न हि पशुपालाङ्गनानो यशोदा नो नो धन्ये क्षणास्मस्त्रिजगति वयमेवेति सर्वे शशंसुः। पूर्णं ब्रह्मैव साक्षान् निरवधि परमानन्द सान्द्र प्रकाशम् गोपेषु त्वं व्यलासीर्न खलु बहुजनैस्तावदा वेदितो भूः। दृष्ट्वा तत्त्वां तदेदं प्रथममुपगते पुण्यकाले जनौगाः पूर्णानन्दा विपापा सरसमभिजगुस्त्वत्कृतानि स्मृतानि चाणूरो मल्लवीरस्तदनु नृपगिरा मुष्टिको मुष्टिशाली त्वां रामं चाभिपेदे जट जटिति मितो मुष्टिपातातिरूक्षम् उत्पातापातनाकर्षण विविधरणान्यासतां तत्र चित्रं मृत्योः प्रागेव मल्ल प्रभुरगमदयं भूरिशो बन्धमोक्षान् हादिक्कष्टं कुमारौ सुललित वपुषौ मल्लवीरौ कठोरौ न द्रक्ष्यामो व्रजामस्त्वरितमिति जने भाषमाणे तदानीं चाणूरन्तं करोद्ब्राह्मण विगलदसुं पोतयामासितोर्व्यां पिष्टो भून्मुष्टिकोऽपि द्रुतमत हलिना नष्टशिष्टै ददावे कंसः संवार्य तूर्यं कलमतिरविदन् कार्यमार्यान् पितृंस्तान् आगन्तुं व्याप्तमूर्तेस्तव च समशिषद्दूरमुत्सारणाय रुष्टो दुष्टोक्तिभिस्त्वं गरुड इव गिरिं मञ्च मञ्चन्नुदञ्च खड्गव्यावल्गदुस्सङ्ग्रहमपि च हठात् प्राग्रहीरौग्रसेनिम् सद्यो निष्पिष्ट सन्धिं भुवि नरपतिमापात्य तस्योपरिष्टा त्वय्यापात्ये तदैव त्वदुपरि पतिता नाकिनां पुष्पवृष्टिः किं किं ब्रूमस्तदानीं सततमपि भिया त्वद्गतात्मा स भेजे सायुज्यं त्वद्वदोता परमपरमियं वासना कालनेमेहे तद्भ्रातृनष्टपिष्ट्वा द्रुतमत पितरौ सन्नमन्नुग्रसेनं कृत्वा राजानमुच्चैर्यदुकुलमखिलं मोदयन् कामदानैः भक्तानामुत्तमञ्चोदवमरगुरोराप्तनीतिं सकायं लब्ध्वा तुष्टो नगर्यां पवनपुरपतेरुन्दिमे सर्वरोगान्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। தசகம் 76 உத்தவ தௌத்தியம் உத்தவர் தூத் கத்வா சாந்தீபணிமத சதுஷ்ஷஷ்டி மாத்ரைரகோபிः சர்வஜ்ஞஸ்த்வம் சக முசலினா சர்வ வித்யாம் गृहीत्वा புத்திரம் நஷ்டம் யமநிலயனாத் ஆஹ்ருதம் தக்ஷிணார்த்தம் தத்வா தஸ்மை நிஜபுரமகாநாதயன் பாஞ்சஜன்யம் ஸ்மிருத்வா ஸ்மிருத்வா பசுபசுதிருஷக பிரேம பார பிரணுன்னாக காருண்யேன த்வமபி விவசக பிராகினோருத்த தம் கிஞ்சாமுஷ்மை பரமசுஹൃദே பக்தவர்யாய தாசாம் பக்த்யுத்ரேகம் சகல புவனே துர்லபம் தர்ஷயிஷ்யன் त्वन्माहात्म्य प्रतिमपिशुनं गोकुलं प्राप्य सायं त्वद्वाताभिर्बहुसरमया मासनन्दं यशोदां प्रातर्दृष्ट्वा मणिमयरतं शङ्किताः पङ्कजाक्ष्यः श्रुत्वा प्राप्तं भवदनुचरं त्यक्तकार्या समीयुः दृष्ट्वा चैनं त्वदुपमलसद्वेषभूषाभिरामं स्मृत्वा स्मृत्वा तव विलसितान् युच्चकैस्तानि तानि रुद्धालापाः कथमपि पुनर्गद्गदां वाचमूचुः सौजन्यादि निज परभिदाम् अप्यलं विस्मरन्त्यः श्रीमन् किं त्वं पितृजनकृते प्रेषितो निर्दयेन क्वासौ कान्तो नगरसुदृशां हाहरेनातपायाः आश्लेषाणामृतवपुषो कन्तते चुम्बनानाम् उन्मादानां कुहकवचसां विस्मरेत् कान्तका वा रासक्रीडालुलितललितं विश्लतत्केशपाशं मन्दोद्भिन्नश्रमजलकणं लोभनीयं त्वदङ्गं कारुण्याब्दे सकृदपि समालिङ्गितुं दर्शयेति प्रेमोन्मादाद् भुवनमदन त्वत्प्रिया स्वां विलेपुः एवं प्रायैर्विवशवचनैराकुला गोपिकास्ताः त्वत्सन्देशैः प्रकृतिमणयत् सोत विज्ञानगर्भैः भूयस्ताभिर्मुदितमतिभिस्त्वन्मयीभिर्वधूभिः तत्तद्वार्ता सरसमणयत् कानिचिद्वासराणि। त्वत्प्रोद्गानैः सहितमनिशं सर्वतो गेहकृत्यं त्वद्वार्तैव प्रसरति मितः सैव चोत्स्वापलापाः चेष्टाः प्रायस्त्वदनुकृतयस्त्वन्मयं सर्वमेवं दृष्ट्वा तत्र व्यमुखदधिकं विस्मयादुद्धवोऽयं राधाय मे प्रियतममिदं मत्प्रियैवं ब्रवीति त्वं किं मौनं कलयसि सखि मानिनि मत्प्रियेव इत्याद्येव प्रवदति सखि त्वत्प्रियो निर्जने माम् इत्थं वादैररमयदयं त्वत्प्रियामुत्पलाक्षीम् एष्यामिद्रागणुपगमनं केवलं कार्यभारात् विश्लेषेऽपि स्मरणदृढता सम्भवान्मास्तु खेदः ब्रह्मानन्दे मिलति न चिरात् सङ्गमो वा वियोगः तुल्यो वस्यादिति तव गिरो सोकरोन्निर्व्यतास्ताः एवं भक्तिः सकलभुवनेनेक्षिता न श्रुता वा किं शास्त्रौघैः किमिह तपसा गोपिकाभ्यो नमोऽस्तु इत्यानन्दाकुलमुपगतं गोकुलादुद्धवं तं दृष्ट्वा हृष्टो गुरुपुरपते पाहि मामामयौगात्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। தசகம் 77 உபஸ்லோக உற்பத்திஹி ஜராசந்தாதி யுத்தம் ச. உபஸ்லோகனின் பிறப்பும் ஜராசந்தன் முதலியவர்களோடு நடந்த போரும். சைரன்யாஸ்ததனு சிரம் ஸ்மராதுராய யாதோ பூசுலலிதமுத்தவேன சார்தம் ஆவாசம் த்வதுபகமோத்சவம் சதைவ ध्यायन्त्या प्रतिदिनवास सज्जिकायाः उपगते त्वयि पूर्णमनोरथां प्रमद सम्भ्रमकं प्रपयोदरां विविधमाननमाददति मुदा रखसितां रमयां च कृशे सुखम् पृष्ठावरं पुनरसो आवृणोद्वराकी भूयस्त्वया सुरतमेव निशान्तरेषु सायुज्यमस्त्विति वदेद्बुधयेव कामं सामीप्यमस्त्वनिशमित्यपि नाब्रवीत् किम् ततो भवान् देव निशासु कासु चेत् मृगीदृशं तां निभृतं विनोदयन् अदादुपश्लोक इति श्रुतं सुतं स नारदात् सात्वत तन्त्रविद्बभौ अक्रूरमन्दिरमितोत बलोद्धवाभ्याम् अभ्यर्चितो बकुनुतो मुदितेन तेन येनं विसृज्य विपिनागत पाण्डवेय वृत्तं विवेदित तथा धृतराष्ट्रचेष्टां विगाता जामातुः परमसुहृदो भोज नृपतेः जरासन्धेरुन्दत्यनवधिरुषान्देत मथुरां रथाद्यैर्योर्लब्धैः कतिपय बलस्त्वं बलयुतः त्रयोविंशत्यक्षौकिनि तदुपनीतं समकृताः बद्धं बलादत बलेन बलोत्तरं त्वं भूयो बलोद्यमरसेन मुमोचितैनं निःशेष दिग्जय समाहृत विश्वसैन्यात् कोऽन्यस्ततो हि बलपौरुषवांस्तदानीं भग्नः स लग्नहृदयोऽपि नृपैः प्रणुन्नो युद्धं त्वया व्यधित षोडश कृत्व एवम् अक्षौकिनी शिव शिवास्य जगन्त विष्णु सम्भूय सैकणवती त्रिशतं तदानीम् अष्टादशेस्य समरे समुपेयुषि त्वं दृष्ट्वा पुरोत यवनं यवनत्रिकोट्या त्वष्टाविदाप्य परमाशु पयोधि मध्ये तत्रातयोगबलतः स्वजनाननैषीः पद्भ्यां त्वं पद्ममाली चकित इव पुरा निर्गतो धावमानो म्लेचेशेनानुयातो वद सुकृतविहीनेन शैलेन्यलैषीः सुप्तेनाङ्घ्र्याहतेन द्रुतमतमुचुकुन्देन भस्मीकृतेऽस्मिन् भूपायास्मै गुहान्ते सुललितवपुषा तस्तिषे भक्तिभाजे ऐक्ष्वाकोऽहं विरक्तोऽस्म्यखिल नृपसुखे त्वत्प्रसादैककाङ्क्षी हा देवेति स्तुवन्तं वरविततिषुतं निःस्पृहं वीक्ष्य हृष्यन् मुक्तेस्तुल्यां च भक्तिं दुतसकलमलां मोक्षमप्याशु दत्त्वा कार्यं हिंसा विशुद्ध्यै तप इति च तदा प्रातलोकप्रतीत्यै तदनु मथुरां गत्वा हत्वा चमूं यवनाकृतां मगधपतिना मार्गे सैन्यैः पुरेव निवारितः चरमविजयं दर्पायास्मै प्रदाय पलायितो जलधिनगरीं यातो वातालयेश्वर पाहि मां। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। தசகம் 78 துவாரகா வாசக ருக்மிணி சந்தேஷ பிராப்திஹி ச. கண்ணன் துவாரகையில் வாழ்தலும் ருக்மிணியின் செய்தி அறிதலும். त्रिदशवर्धकिवर्धितकौशलं त्रिदशदत्तसमस्तविभूतिमद् जलधिमध्यगतं त्वमभूषयो नवपुरं वपुरञ्चितरोचिषा। ददुषिरेवत भूभृतिरेवतीं हलभृते तनया विदिशासनात् महितमुत्सवघोषमपूपुषस् समुदितैर्मुदितैः सह यादवैः। अथ विदर्भसुतां खलु रुक्मिणीं प्रणयिनीं त्वयि देव सहोदरः स्वयमदित्सततेदि महीभुजे स्वतमसा तमसाधुमुपाश्रयन्। चिरधृतप्रणया त्वयि बालिका सपदि काङ्क्षितभङ्गसमाकुला तव निवेदयितुं द्विजमादिशत् स्वकदनं कदनङ्गविनिर्मितं। द्विजसुतोऽपि चतुर्णमुपाययौ तव पुरं हि दुराश दुरासदं मुदमवाप च सादरपूजितः स भवता भवतापहृता स्वयं। स च भवन्तमवोचत कुण्डिने नृपसुता खलु राजति रुक्मिणी त्वयि समुत्सुकया निजधीरता रहितया हितया प्रहितोऽस्म्यहम्। तव हृतास्मि पुरैव गुणैरहं हरति मां किल चेदि नृपोऽधुना अयि कृपालय पालय मामिति प्रजगदे जगदेकपते तया। अशरणां यदि मां त्वमुपेक्षसे सपदि जीवितमेव जहाम्यहम् इति गिरा सुतनोरतनोद्भृशं सुहृदयं हृदयं तव कातरम्। अकथयस्त्वमतैनमये सखे तदधिका मम मन्मथवेदना नृपसमक्षमुपेत्य हराम्यहं तदयितां दयितामसि ते क्षणा। प्रमुदितेन च तेन समं तथा रथगतो लघुकुण्डिनमेयिवान् गुरुमरुत्पुरनायक मे भवान् वितनुतां तनुतां निखिलापदां। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। தசகம் 79 ருக்மிணி ஹரணம் ருக்மிணி விவாகம். பலசமேத பலானுகதோ பவான் புரமகாகத பீஷ்மகமானித द्विजसुतं त्वदुपागमवादिनं धृतरसा तरसा प्रणनामसा। भुवनकान्तमवेक्ष्य भवद्वपुर्नृपसुतस्य निशम्य च चेष्टितं विपुलकेदजुषां पुरवासिनां सरुदितैरुदितैरगमन्निशा। तदनुवन्दितुमिन्दुमुखी शिवां विहितमङ्गलभूषणभासुरा निरगमद्भवदर्पितजीविता स्वपुरतः पुरतः सुभटावृता। कुलवधूभिरुपेत्य कुमारिका गिरिसुतां परिपूज्य च सादरं मुहुरया च तत्पदपङ्कजे निपतिता पतितां तव केवलम्। समवलोक कुतूहलसङ्कुले नृपकुले निभृतं त्वयि च स्थिते नृपसुता निरगाद्गिरिजालयात् सुरुचिरं रुचिरञ्जितदिङ्मुखा। भुवनमोहनरूपरुचा तदा विवशिता किल राजकदम्बया त्वमपि देव कटाक्षविमोक्षणैः प्रमदया मदया च कृशेमणा। क्वनु गमिष्यसि चन्द्रमुखीति तां सरसमेत्य करेण हरन् क्षणात् समधिरोप्य रतं त्वमपाकृता भुवि ततो विततो निनदो द्विषाम्। क्वनु गतः पशुपाल इति क्रुधा कृतरणा यदुभिश्च जिता नृपा न तु भवानुदचाल्यत तैरको पिशुनकैः शुनकैरिव केसरी। तदनु रुक्मिणमागतमाहवे वदमुपेक्ष्य निबध्य विरूपयन् हृतमदं परिमुच्य बलोक्तिभिः पुरमया रमया सह कान्तया। नवसमागमलज्जितमानसां प्रणयकौतुकजृम्भितमन्मताम् अरमयः खलु नातयता सुखं रहसितां हसितां शूलसन्मुखीं विविधनर्मभिरेव महर्निशं प्रमदमाकलयन् पुनरेकदा ऋजुमते किल वक्रगिरा भवान् वरतनोरतनोदतिलोलताम्। तदधिकैरतलालनकौशलैः प्रणयिनीमधिकं सुखयन्निमां अयि मुकुन्द भवच्चरितानि नः प्रगदतां गदतान्तिमपाकुरु। श्रीहरये नमः. கோபிகா ஜீவனஸ்மரணம். கோவிந்த கோவிந்தா. தசகம் 80 ஸ்யமந்தக உபாக்கியானம். ஸ்யமந்தகமணியின் கதை. சத்ராஜிதஸ்த்வமத லுப்தவதர்க்கலப்தம் திவ்யம் ஸ்யமந்தகமணிம் பகவன்னயாச்சீஹி தத்காரணம் பகுவிதம் மம பாதி நூனம் தஸ்யாத்மஜாம் த்வயி ரதாம் சலதோ விவோடும் அதத்தம் தம் துப்யம் மணிவரமணேனால்பமனசா பிரசேனஸ்தத்பிராதா கலபுவி வகன் பிராப மிருகயாம் அகன்னேனம் சிம்ஹோ மணிமகசி மாம்ச பிரமவசா கபீந்திரஸ்தம் ஹத்வா மணிமபி ச பாலாய ததிவான் சசம்சு சத்ராஜித்கிரமனுஜனாஸ்வாம் மணிஹரம் ஜனானாம் பீயூஷம் பவதி குணினாம் தோஷகணிகா ததः சர்வஜ்ஞோபி ஸ்வஜனசகிதோ மார்கணபரக பிரசேனம் தம் திருஷ்ட்வா ஹரிமபி கதோ புः கபிகுஹாம் பவந்தமவிதர்க்கயன்னதிவயா ஸ்வயம் ஜாம்பவான் முகுந்த சரணம் ஹிமாம் கைஹரோதுமித்யாலபன் விபோ ரகுபதே ஹரே ஜய ஜயேத்யலம் முஷ்டிபிः சிரம் स्तव समर्चनं व्यதித பக்த சூடாமணிः புத்வா ததேன தத்தாம் நவரமணிம் வரமணிம் ச பரிகிருண்ணன் அனுகிருண்ணன் நமுமாகா சபதி ச சத்ராஜிதே மணிம் பிராதாக ததனு சகலு व्रीलालोलो விலோல விலோச்சனா துஹிதரமகோ தீமான் பாமாம் கிரைவ பரார்ப்பிதாம் அதிதமணினா துப்யம் லப்யம் சமேத்ய பவானபி பிரமுதிதமனாஸ்தஸ்யைவாதான் மணிம் ககநாசயக व्रीलाकुलां ரமயதி त्वयि சத்யபாமாம் கௌந்தேயதாக கதயாத குரூன் பிரயாதே ஹீகாந்தினேய கிருதவர்ம கிரா நிபாத்ய சத்ராஜிதம் சததனுர்மணிமாஜஹார शोकात् குரூனுபகதாம் அவலோக்ய காந்தாம் ஹத்வா द्रुतं शतधनुं समहर्षयस्ताम् रत्ने सशङ्क इव मैथिलगेहमेत्य रामो गदां समशिशिक्षित धार्तराष्ट्रम् अक्रूर एष भगवन् भवदिच्छयैव सत्राजितः कुचरितस्य युयोज हिंसाम् अक्रूरतो मणिमणा हृतवान् पुनस्त्वं तस्यैव भूतिमुपदातुमिति ब्रुवन्ति भक्तस्त्वयि स्थिरकरः स हि गान्धिनेयस्तस्यैव कापतमतिः कथमीश जाता विज्ञानवान् प्रशमवानहमित्युदीनं गर्वं ध्रुवं शमयितुं भवता कृतैव यातं भयेन कृतवर्मयुतं पुनस्तं आहूय तद्विनिहितं च मणिं प्रकाश्य तत्रैव सुव्रतधरे विनिधाय तुष्यन् भामाकुचान्तरशयः पवनेशपायाः. श्रीहरये नमः. गोपिका जीवनस्मरणं. गोविन्द गोविन्द. ஸ்ரீகிருஷ்ணபாதாம்புஜம். மங்களம் மஞ்சுளம் கிருஷ்ணபாதாம்புஜம் மாங்கல்யதாயகம் கிருஷ்ணபாதாம்புஜம் சங்கடநாசனம் கிருஷ்ணபாதாம்புஜம் சந்தோஷதாயகம் கிருஷ்ணபாதாம்புஜம் துஷ்டவிநாசனம் கிருஷ்ணபாதாம்புஜம் சிஷ்டஜனப்ரியம் கிருஷ்ணபாதாம்புஜம் முக்திப்ரதாயகம் கிருஷ்ணபாதாம்புஜம் சக்திப்ரதாயகம் கிருஷ்ணபாதாம்புஜம் சன்மயம் சின்மயம் கிருஷ்ணபாதாம்புஜம் கல்மஷநாசனம் கிருஷ்ணபாதாம்புஜம் நிஷ்கலம் நிஸ்துலம் கிருஷ்ணபாதாம்புஜம் நித்ய நிராமயம் கிருஷ்ணபாதாம்புஜம் ஆனந்ததாயகம் கிருஷ்ணபாதாம்புஜம் ஆகுலநாசனம் கிருஷ்ணபாதாம்புஜம் மோதப்பிரதாயகம் கிருஷ்ணபாதாம்புஜம் மோகவிநாசனம் கிருஷ்ணபாதாம்புஜம் ஸ்ரீ குருவாயூபுரேஷ பாதாம்புஜம் ஸ்ரீ ஸ்ரீதாயகம் கிருஷ்ணபாதாம்புஜம் நித்யம் நமஸ்கரோ நித்யம் பஜ பஜ நித்யம் ஸ்மர ஸ்மர கிருஷ்ணபாதாம்புஜம் நித்யம் ஸ்மர ஸ்மர கிருஷ்ணபாதாம்புஜம் நித்யம் ஸ்மர ஸ்மர கிருஷ்ணபாதாம்புஜம்.